सेवन्तिका बकुल पकपाटलाब्जे पूर्णागजाते करवे रसाल पुष्पे बिल्वा प्रवाय तुलसे दलमञ्जरे त्वं पूजयामि विघ्ने स्वर में प्रसीद। नाना सुगंध पुष्पाणि प्रातः कालोद्भवाणि च पुष्पाञ्जलिर्मया दत्ता गृहाणां विघ्नेश्वर मन्त्रपुष्पाञ्जलिं समर्पयामि। ॐ प्रदक्षिणा श्री गणेशाम्बिकाभ्यां नमः। ओम जय तीर्थ क्षेत्रधानि प्रचरन्ति ग्रहस्था निखङ्गिणः तेखाग्वं सर्वस्रयो जणेव धनवानि तन्मसिः पदे पदे वा परिपूजकेभ्यः सदा।